शैत्याधिकेऽस्मिन् सूर्यरश्मिरहिते दिवसे सोष्णाः प्रणमाञ्जलयः प्रददामि श्रोतृवृन्देभ्यः। ख्रिस्तीय नववर्षस्य हार्दाः शुभाशयाश्च। साम्प्रतं भवन्तः शृण्वन्ति संस्कृत साप्ताहिकीति कार्यक्रमम्, यत्र वयं संस्कृत जगतः नानाविधान् ज्ञानानुरञ्जकान् घटनाक्रमान् सूचनाश्च आकर्णयामः। अहमस्मि कार्यक्रमस्यास्य समुद्घोषकः कृष्णप्रसादोपाध्यायः। मान्याः, संस्कृतभाषायां नास्ति सुभाषितानां नीतिवचनानां च न्यूनता। भवन्तस्तु जानन्त्येव अस्यां भाषायां नीत्युपदेशानां महत्तमः संग्रहः अस्तीति। विवेकपूर्णनिर्णयस्य संविधानप्रस्तुतिर्नाम नीतिः। शृणुमस्तावत् परोपकारविषयकम् अद्यतनं सुभाषितम्। सुमधुरस्वरेण च प्रस्तौति श्री पुनीत त्रिपाठी। मूलम् भुजङ्गैः शिखरम् प्लवङ्गैः शाखाविहङ्गैः कुसुमानि भृङ्गैः श्रितम् सदा चन्दनपादपस्य परोपकाराय सतां विभूतयः। अर्थात जिस प्रकार चंदन के वृक्ष पर आधार पर सर्प है, शीर्ष पर बानर हैं, शाखाएं पक्षियों से भरी हुई हैं और फूलों पर मधुमक्खियां भिनभिना रही हैं, वो इन सभी प्राणियों को आश्रय देता है। ठीक उसी प्रकार सज्जन व्यक्ति किसी भी कीमत पर दूसरे के लिए परोपकार करते रहते हैं। पुनीताय साधुवादान् प्रददन् अग्रे सरामि। मित्राणि, मन्येऽहं स्मरन्ति भवन्तः सर्वे यत् प्रसङ्गः इति अस्ति अग्रिमा प्रस्तुतिः। सर्वैरपि ज्ञायते च प्रायः कः प्रस्तौतीति। तदर्थं चलामस्तावत् नरेन्द्र दत्त सेमवालं प्रति, यः इदानीं सुमधुरध्वनिना सह श्रावयति प्रसङ्गमेकम्। विश्वं दर्पणदृश्यमाननगरी तुल्यं निजान्तर्गतम् पश्यन्नात्मनि मायया बहिरिवोद्भूतं यथा निद्रया। सम्मान्याः श्रोतारः, अस्मात् प्रसङ्गादनन्तरम् आसप्ताहं प्रसार्यमाणाः वार्ताः प्रस्तूयन्ते। वस्तुतः आकाशवाण्याः प्राथमिकं दायित्वमपि अस्ति वार्ता प्रसारणमेव। कार्यक्रमस्यास्य भागेऽस्मिन् साप्ताहिक्यः वार्ताश्च प्रस्तौति डॉक्टर सुषमा। आरक्षि महानिदेशकानां महानिरीक्षणानां च 3 दिवसीय अखिल भारतीय सम्मेलनं जयपुरे समारब्धम्। निर्वाचन आयोगेन पञ्जीकृत अपर अभिसंस्तुत राजनीतिक दलानां निर्वाचन चिह्नानि आवेदनस्य प्रारूपे संशोधितम्। उत्तरप्रदेशे 28,900 विद्यालयेभ्यः प्रधानमन्त्री श्रीयोजनायाः पूर्वचरणान्तर्गतं नूतन स्वरूपः प्रदत्तः। उत्तरभारतस्य बहुषु क्षेत्रेषु शीतलहर्याः प्रकोपः प्रवर्तते। महिला क्रिकेट 3 दिवसीय श्रृंखलायाः प्रथम 20-20 प्रतिस्पर्धायां भारत ऑस्ट्रेलिया देशयोर्मध्ये स्पर्धा सञ्जाता। प्रधानमन्त्रिणा नरेन्द्र मोदिना जनवरी 8 दिवसे दृश्य श्रव्य छायांकन माध्यमेन विकसित भारत संकल्प यात्रायाः लाभार्थिभिः साकं सम्भाषणं विहितम्। भारतीय सूचना सेवायाः पूर्व वरिष्ठाधिकारी श्रीमती N.J. कृष्णा दिवंगता। युवा प्रकरणानां खेल मन्त्रालयेन राष्ट्रिय खेल प्रोत्साहन पुरस्काराणां घोषणा विहितास्ति। धन्यवादाः प्रदीयन्ते सुषमायै। साप्ताहिकवार्ताभ्यश्च पश्चात् वयं ज्ञानविज्ञाननिदर्शनप्रभागं प्रस्तौमः। अद्य एतस्मिन् उपक्रमे साक्षात्कारार्थम् अस्माभिः सह अतिथित्वेन समुपस्थितोऽस्ति
आचार्यः झोपाख्यः सुन्दरनारायणः, वेदविषयस्य प्राध्यापकः झावर्यः श्री लाल बहादुर शास्त्री विश्वविद्यालये अध्यापनरतोऽस्ति। महोदयस्य वेद पौरोहित्य गणितादि विषयिकी ज्ञान सरणिः का अस्तीति वयं जानीमः प्रभागेऽस्मिन्। भवता सह संवादं च विदधाति सुश्री निधि तिवारी। मे प्रियाः श्रोतृन्दाः, आकाशवाण्याः संस्कृत साप्ताहिकी इति कार्यक्रमस्य ज्ञान विज्ञानक्रमे अद्य अस्माभिः सह विराजन्ते श्री लाल बहादुर शास्त्री राष्ट्रिय संस्कृत विश्वविद्यालयस्य वेद विभागस्य प्राध्यापकाः महर्षि वादरायण व्यास पुरस्कारेण राष्ट्रपति सम्मानेन सम्मानिताः डॉक्टर सुन्दर नारायण झा वर्यः। सुस्वागतम् अस्ति अत्र भवताम्। महोदय, यथा सर्वे जनाः श्रुतवन्तः यत् यज्ञो वै श्रेष्ठतमं कर्म, कथम् इयं लोकोक्तिः प्रचलिता जाता, कथम् इयं पङ्क्तिः कार्यं विदधाति, कृपया इत्येतस्य वाक्यस्य व्याख्यां कुर्वन्तु। महोदय, सुष्ठु प्रश्नः अस्ति। इयं पङ्क्तिः यज्ञो वै श्रेष्ठ लोकोक्तिः नास्ति, ब्राह्मण वचनं। शतपथ ब्राह्मणे यदा यज्ञस्य वर्णनं याज्ञवल्क्येन महर्षिणा कृतं तदानीं तस्मिन्नेव यज्ञो वै श्रेष्ठतमं कर्म इति कथनेन अत्र तम प्रत्ययः वर्तते। वेदेषु इयं वैशिष्ट्यम् इदं दृश्यते। लोके श्रेष्ठ शब्दे तम प्रत्ययस्य विधानं न भवति। इयं वैदिकी भाषा, अत एव श्रेष्ठतमं कर्म इति कर्म चतुर्विधं भवति। चतुर्विधेषु कर्मसु वैधरेण स्वकीयायां व्याख्यायां उक्तमस्ति यत् बन्धुभृत्य वर्गादि पोषणात्मकं कर्म इति सामान्य प्रशस्तं सर्वे जनाः। अप्रशस्तं खलु वध बन्ध चौरादिकम् अप्रशस्तं निन्द्यं द्वितीयं कर्म। श्रेष्ठं कर्म वापि तडागादि खननं येन सर्वेषां कल्याणं भवति पशुपक्षिणः अपि जलं। परन्तु यज्ञ सदृशं यत् कर्म तत् श्रेष्ठतमं कर्म, यतोहि ऐहिलौकिक पारलौकिक उभयविधम् औन्नत्यं तत्र दृश्यते, फलितं भवति। अत एव यज्ञो वै श्रेष्ठतमं कर्म इति कथनं समीचीनमस्ति ब्राह्मण वचनं। इदं प्रचलितं वर्तते एतदेव, यतोहि यज्ञ शब्दस्य अर्थः भवति यज्ञोऽयमुच्यते धर्म। यागादिरेव धर्म इति अर्थसङ्ग्रहे लौगाक्षि भास्करेण उक्तं। यागादिरेव धर्म। धर्मः यदि प्रथमः भवति कश्चित् तर्हि यज्ञ एव धर्मः। यज्ञ शब्दस्य निष्पत्तिः भवति यज् धातोः। यज् धातोः नन् प्रत्यये कृते सति यज्ञ शब्दो निष्पद्यते। तस्य अर्थः भवति एकस्मात् अनेकस्मिन् आरोहणं यज्ञः, अनेकस्मात् एकस्मिन् अवतरणं योगः। युजिर् योगे धातोः योग शब्दो निष्पद्यते। योग यज्ञयोः अयमेव भेदः। एकस्मात् अनेकस्मिन् आरोहणं यज्ञः, अनेकस्मात् एकस्मिन् अवतरणं योगः इति यज्ञयोगयोः शब्दार्थयोः अर्थाः सन्ति। अस्तु गुरुवर्य, शोल्बसूत्रं वेदाङ्गस्य अभिन्नाङ्गत्वेन अभिज्ञायते। आचार्य, शोल्बसूत्रे अपि किं गणितस्य पायि इत्येतस्य मानं दरीदृश्यते। यथा भवन्तः अहं जानामि यत् यागादि कर्मणि गणितस्य नियमाः अपि परिकल्पितवान्, कृपया इत्यपि प्रापयन्तु। वेदस्य 6 अङ्गानि सन्ति। तेषु 6 अङ्गेषु कल्पं यद् अङ्गं हस्तौ कल्पोऽथ पठ्यते हस्तरूपं वर्तते। हस्तेन अस्माभिः क्रियाकलापं भवति। हस्तमाध्यमेन पादमाध्यमेन शरीरस्य अङ्गमाध्यमेन यानि कर्माणि भवन्ति तानि सर्वाण्यपि कर्माणि कल्पशास्त्रोक्तानि भवन्ति। हस्तौ कल्प पठ्यते। कल्पसूत्रस्य चतुर्विधं कल्पसूत्रं भवति। चतुर्विध विभागः कल्पसूत्रस्य। प्रथमं तु श्रौत्रं, द्वितीयं गृह्यसूत्रं, तृतीयं धर्मसूत्रं, चतुर्थं शुल्बसूत्रं। शुल्बसूत्रं खलु श्रौतसूत्रस्य परिशिष्ट भागः। श्रौतसूत्रस्यैव परिशिष्ट भागः शुल्बसूत्रम् अस्ति। शुल्बसूत्रेषु ज्यामिति गणितस्य सिद्धान्ताः। ज्यामितौ किं भवति? चतुर्वर्गस्य निर्माणं, त्रिभुजस्य निर्माणं। त्रिभुज कृते शुल्बसूत्रे प्रौग शब्दस्य प्रयोगः वर्तते। प्रौगः इत्युक्ते त्रिभुजः। अस्तु। त्रिभुजस्य निर्माणं कथं भवेत्? त्रिभुज क्षेत्रस्य मापनं कथं भवेत्? क्षेत्रफल निर्धारणं कथं भवेत्? इति सर्वेपि सिद्धान्ताः
सुल्भ सूत्रे व्यापृताः सन्ति, वर्णिताः सन्ति। सुल्भ सूत्रे अन्य यज्ञ वेदीनां निर्माण काले चतुर्भुजाकार वर्गस्य निर्माणं भवति, वृत्तस्य निर्माणं भवति, वृन्त निर्माणं भवति। वृन्तः भवति यथा फलेषु तस्य डण्ठल इति भवति फलेषु, तस्य नाम अस्ति वृन्त। तो सर्वेषु फलेषु वृन्ताकं वा भवतु, रक्तांगं वा भवतु, यत्किमपि भवति, व्यञ्जनादिकमपि तत्रापि वृन्तः भवति। वृन्तस्य निर्धारणं करणीयं भवति। कथं निर्धार्येत तस्य सूत्रं तत्र वर्तते। सुल्भसूत्रे विशेष रूपेण पाई इत्यस्य प्रयोगः तत्र दृश्यते। यदा वृत्ताकार क्षेत्रस्य यत् क्षेत्रफलं वर्तते तावत् क्षेत्रफल परिमितं यदि चतुरस्राकारं क्षेत्रं कश्चित् विन्यस्यते अस्माभिः, तस्मिन् काले पाई इत्यस्य मानं किं भवति इत्यस्य आवश्यकता प्रतीयते। यतोहि सूत्रम् अस्ति सुल्भसूत्रस्य चतुरस्रं मण्डलं चिकीर्षन् मध्यात् अंशे निपात्य पार्श्वतः परिलिख्य तत्र यत् अतिरिक्तं भवति तस्य तृतीयेन सह मण्डलं परिलिखेत् स्वसमाधिः इति। चतुरस्र क्षेत्रस्य मण्डलाकार क्षेत्र रूपेण परिवर्तनं यदा अस्माभिः क्रियते तदानीम् अस्य सूत्रस्य प्रयोगः क्रियते। चतुरस्राकार क्षेत्रस्य वृत्ताकार रूपेण यदा परिवर्तनं क्रियते तत्र द्वितीयं सूत्रं वर्तते। मण्डलं चतुरस्रं चिकीर्षन् विस्कम्भं 15 भागान् कृत्वा द्वौ उद्धरेत् शेषः करणि। एवं प्रकारेण तत्र वृत्तस्य यद् व्यासः वर्तते तस्य 15 समविभागः क्रियते। तेषु 15 विभागेषु 2 विभागौ त्याज्यौ भवतः। अतिरिक्ताः ये 13 भागाः सन्ति तान् आदाय रेखाः क्रियते चतुर्षु दिक्षु। तर्हि यत् वर्गाकारं क्षेत्रम् अस्माकं पुरतः आयाति तत् क्षेत्रं वृत्ताकारस्य यत् क्षेत्रफलं तत् क्षेत्रफल समतुल्यं क्षेत्रफलम् समचतुरस्रं भवति इति। तत्र पाई इत्यस्य मानं किं भवति इति अस्माभिः परिकल्प्यते। सर्वे जनाः जानन्ति यत् पाई इति संकेताक्षरं भवति। पाई इत्यस्य अर्थः किं भवति केनापि न जानामि। यतोहि संकेताक्षरस्य किमपि कश्चिदपि अर्थः न भवति। रक्तवर्णः अस्ति खलु, रक्तवर्णस्य कः अर्थः कोऽपि न वक्तुं शक्नोति, परन्तु रक्तवस्त्रं रक्तकर्गजम् इति उदाहरणरूपेण प्रस्तोतुं शक्यते इत्येव तावत्। अस्तु गुरुवर्य, यदि किमपि एतदतिरिच्य पाई इत्यस्य मानमस्ति तर्हि तपि वक्तुं शक्यते। शोभनं। यथा इदानीम् अस्माभिः उक्तं चतुरस्रं मण्डलं चिकीर्षन्। यदि चतुरस्राकार क्षेत्रस्य मण्डलाकार रूपेण परिवर्तनम् अस्माभिः क्रियते तर्हि किं कर्तव्यं? मध्यात् अंशे निपात्य। मध्यात् अंशे निपात्य इत्युक्ते कोणदिशातः कोणदिशायाः छेदनं कर्तव्यम्। चतुरस्रस्य ये समान भागाः कोणभागाः सन्ति तेषां कोणभागानां चतुर्णाम् अपि कोणभागानां छेदनं कर्तव्यम्। यत्र द्वयोः रेखायाः उपरि सम्मेलनं भवति मध्ये तत् केन्द्रबिन्दुः। तस्मात् केन्द्रबिन्दुतः प्रकालम् आदाय यत् पार्श्वमानि भवति दक्षिणभुजा वामभुजा वा चतुरस्रस्य तावत् परिमितं यदा प्राप्यते कोण दिशा भागे यत् अस्माभिः रेखा कृता आसीत् तत्र पुनः तावती एव रेखा कर्ता बिन्दु कर्ता। अस्तु। तत् शेष भागस्य पुनः त्रिविधा विभाजनं कर्ता। भागत्रयं कर्तव्यम्। आङ्ग्लभाषायां रेडियस् एवं रेडियस् इत्यस्य यद् मानं भवति तद् मानं केन्द्रबिन्दुतः कोण दिशा पर्यन्तम् आनेतव्यं प्रकालम्। तदनन्तरं यत् शिष्ट भागं भवति तस्य भागस्य भागत्रयेन विभाजनं कर्तव्यम्। प्रथमं भागम् आदाय यद् वृत्तं परिलिख्यते तस्य वृत्तस्य यत् क्षेत्रफलं तत् क्षेत्रफलं चतुरस्रस्य क्षेत्रफलस्य समतुल्यं भवति। शोभनम् इति सूत्रकारस्य सिद्धान्तः। अस्तु गुरुवर्य, वयम् आशास्महे यत् भवतां विचारेभ्यः अस्माकं श्रोतारः निश्चप्रचं लाभान्विताः अभवन्। आकाशवाण्याः एतस्मै विशिष्ट संवादाय भवद्भ्यः धन्यवादाः। नमो नमः। नमो नमः। धन्यवादः। आभार भार भरिता स्मः वयं श्रीमन्तं झावर्यं प्रति। धन्यवादाश्च प्रयच्छामि निध्यै अपि। माननीयाः श्रोतारः, आसंसारं संस्कृतभाषायाः अध्येतारः
समुपासकाः प्रेमिणश्च किं विशिष्टं व्यवहरन्तः सन्ति इति ज्ञातुं चलामः पुनः पुनीतं प्रति। यो हि संस्कृत दिग्दर्शनस्य अस्मिन् चरणे संस्कृत जगतः विशिष्टाः वार्ताः संकलय्य प्रस्तौति। वार्ताश्च संकलिताः पुरुषोत्तम शर्मणा। नवदिल्ली स्थितस्य केन्द्रीय संस्कृत विश्वविद्यालयस्य कुलपतिना श्रीनिवास वरखेड़ी महोदयेन गुरुवासरे गीता ओलम्पियाड इत्याख्यस्य अन्तर्जालपटलस्य शुभारम्भो विहितः। अस्य कार्यक्रमस्य प्रधान संयोजकः प्रोफेसर मदन मोहन झा वर्तते। रामटेकस्थेन कविकुलगुरु कालिदास संस्कृत विश्वविद्यालयेन भारतीय भाषा समितेः अनुदानेन द्विदिवसीया भारतीय भाषानुवाद कार्यशाला आयोज्यते। एषा कार्यशाला ऑनलाइन ऑफलाइन चेति माध्यमद्वयेन शनि रविवासरयोः आयोज्यते। उत्तराखण्ड संस्कृत अकादम्या श्रीमद्भगवत गीता मास महोत्सवम् आलक्ष्य जनपदस्तरीयान्तर्जालीया गीता संगोष्ठी आयोजयिष्यते। तदनु जनवरी मासस्य 12 दिनाङ्के श्रीमद्भगवद्गीतायां कर्मणो महत्त्वं त्यागस्य रहस्यं चेति विषये प्रोफेसर रामसलाही द्विवेदी महोदयाः निज वक्तव्यं प्रस्तोष्यन्ते। केन्द्रीय संस्कृत विश्वविद्यालयस्य लखनऊ परिसरेण बुधवासरे 7 दिवसीया गोल क्षेत्रीय परिभाषा राष्ट्रिय कार्यशाला उद्घाटिता। सममेव तत्र व्याकरण शास्त्रीया राष्ट्रिय कार्यशाला अपि उद्घाटिता। मित्राणि, सम्प्रति आधुनिकम् एकं बालमनोरञ्जकं गीतं शृण्मः, यत्र वयम् उद्यानं प्रति चलामः डॉक्टर साधनया सह। बालाः कथं सन्ति? अतिशैत्यम्। अहम् उद्यानं गच्छामि। चलन्तु मया सह उद्याने क्रीडन्तु। अद्य अहं कवितां श्रावयामि। कवितायाः शीर्षकः अस्ति उद्यानं गच्छामि। उद्यानं गच्छामि, मित्रैः साकं क्रीडामि, मित्रैः सह एकीभूय लोककार्यं रचयामि। उद्यानं गच्छामि, उद्यानं गच्छामि, लोककार्यं रचयामि। अये गीते लग्नाः श्रोतृवृन्दाः, भारतस्य वैविध्यमेव अस्ति भारतस्य वैशिष्ट्यम्। एतासु एव विशेषतासु भाषागतापि अस्ति एका अन्यतमा विशिष्टता। नाना भाषाभाषिणः सन्तोऽपि वयं स्मः एकात्मभूताः भारतीयाः। इदानीम् एकं भारतं श्रेष्ठं भारतम् इति प्रभागविशिष्टं प्रत्यनुसरामः, यत्र श्रीमती मुदिता वेतालः प्रथमं वाक्यमस्ति मेघदूतं संस्कृत साहित्यस्य प्रसिद्धं खंडकाव्यम् अस्ति। पहला वाक्य है मेघदूत संस्कृत साहित्य का प्रसिद्ध खंडकाव्य है। अवधि में मेघदूत संस्कृत साहित्य के प्रसिद्ध खंडकाव्य होय। द्वितीयं वाक्यमस्ति मेघदूतं महाकवेः कालिदासस्य रचना अस्ति। दूसरा वाक्य है मेघदूतम महाकवि कालिदास की रचना है। अवधि में मेघदूत महाकवि कालिदास के रचना होय। तृतीयं वाक्यमस्ति अस्मिन् काव्ये यक्षेण मेघस्य माध्यमेन निज संदेशः प्रेषितः। तीसरा वाक्य है इस काव्य में यक्ष ने बादल के माध्यम से अपना संदेश भेजा है। अवधि में यह काव्यमा यक्ष बादल के माध्यम से आपन सनेसा भेजे हैं। धन्यवादाः। श्रोतारः, कार्यक्रमविषये भवतां भवतीनां च प्रतिक्रियाः अस्मान् सातत्येन सम्प्रेरयन्ति। सततं भवन्तः भूरि सन्देशान् सम्प्रेषयन्तु इति कामयामहे वयम्। भवन्तः निवेद्यन्ते यत् संस्कृत साप्ताहिकीति विषये निजविचारान् ईमेल माध्यमेन सम्प्रेषयन्त्विति। अस्माकम् ईमेल सङ्केतोऽस्ति sanskritasaptahiki@gmail.com। इदानीम् अत्रैवावसानं कुर्मः। कार्यक्रमस्यास्य अग्रिमे सप्ताहे नवाङ्कमेकम् आदाय पुनरागमिष्यामः। तावदस्तु विरामः। भवतु च समेषां शुभं
मङ्गलमपि।